श्रुतिस्मृतिपुराणानाम् आलयं करुणालयं नमामि भगवत्पादं शङ्करं लोकशङ्करं नमस्तस्यै भगवते शङ्कराचार्यरूपिणे येन वेदान्तविद्येयम् उद्धृता वेदसागरात् शिवशक्त्या युक्तो यदि भवति शक्त प्रभवितुम् न देवं देवो न खलु कुशलस्पन्दितुमपि अतस्त्वामाराध्याम् हरिहरविरिञ्चादिभिरपि प्रणन्तुम् स्तोतुं वा कथमकृतपुण्यप्रभवति तटिल्लेखा तन्मीं तपनशि वैश्वानरमयीं निषण्णां षण्णामप्युपरि कमलानां तव कलां महापद्माटव्याम् हृदि कमलमायेन मनसा महान्तः पश्यन्तो दधति परमाह्लादलहरिं भवानि त्वं दासे मयि वितरदृष्टिम् सकरुणाम् इति स्तोतुम् वाञ्छन् कथयति भवानी त्वमिति यः तदैव त्वम् तस्मै दिशसि निजसायुज्य पदवीम् मुकुन्द ब्रह्मेन्द्रस्फुट मकुट नीराजितपदाम् त्वया हृत्वा वामम् वपुरपरितृप्तेन वा मनसा शरीरार्धम् शम्भोः अपरमपि शङ्के हृतमभूत् यदेतत्वद्रूपम् सकलमरुणाभं त्रिनयनम् कुचाभ्यामानम्रम् कुटिलशिचोडालमुकुटम् जगत्सोते धाता हरिरवति रुद्रः क्षपयते तिरस्कुर्वन्नेतत् स्वमपि वपुरीश स्थिरयति सदा पूर्वः तदिदमनुगृह्णाति च शिवः तवाज्ञामालम्ब्य क्षणचलितयोर्भ्रूलतिकयोः त्रयाणाम् देवानाम् त्रिगुणजनितानाम् तव शिवे भवेत् पूजा पूजा तव चरणयोर्या विरचिता तथा हि त्वत्पादोद्वहन मणिपीठस्य निकटे स्थिता हे ते शश्वत् मुकुलितकरोत्तम् समकुटाः विरिञ्चि पञ्चत्वम् व्रजति हरिराप्नोति विरतिम् विनाशं कीनाशो भजति धनदो याति निधनम् वितन्द्री माहेन्द्री विततिरपि सम्मीलितदृशा महासंहारेऽस्मिन् विहरति सते त्वत्पतिरसौ जपो जल्पः शिल्पम् कलमपि मुद्रा विरचना गतिप्रा दक्षिण्यक्रमणमशनाद्या हुतिविधिः प्रणामः संवेशः सुखमखिलमात्मार्पण दृशा स पर्या पर्यायः तव भवतो यन्मे विलसितम् सुधामप्यास्वाद्या प्रतिभय त्यो हरिणीम् विपद्यन्ते विश्वे विधिशतमखाद्यादिविशदः करालम् यत्क्ष्वेलम् कबलितव तत्कालकलना न शम्भोस्तन्मूलम् तव जननिताटङ्कमहिमा किरीटम् वैरिञ्चम् परिहर पुर कैतभभिदः कठोरे कोटीरे स्खलसि जहिजम्भारिमकुटम् प्रणम्रेष्वेतेषो प्रसभमुपयातस्य भवनं भवस्याभ्युत्थाने तव परिजनोक्तिर्विजयते स्वदेहोद्भूताभिः घृणिभिरणिमाद्याभिरभितो निषेव्ये नित्ये त्वाम् अहमिति सदा भावयति यः किमाश्चर्यं तस्य त्रिनयनसमृद्धिं तृणयतो महासंवर्ताग्निः विरचयति नीराजनविधिम्